रामसखः क्वापि दिने कामद भगवन् गतो भवाति पिनम् सूनुभिरपि गोपानां धेनुभिरपि संवृतो लसत्पेशः सन्दर्शयन् बलाय स्वैरं वृन्दावनश्रियं विमलां काण्डीरैः सह बालैर्बाण्डीरकमागमो वटं क्रीडन् तावत्तावकनिधन स्पृहयालुर्गोपमूर्तिरदयालुः दैत्यप्रलम्बनामा प्रलम्बबाहं भवन्तमापेदे जानन्नप्यभिजानन्निव तेन समं निबद्धसौहार्दः पटनिकटे पटुपशुपव्याभदं द्वन्द्वयुद्धमारब्धः गोपान् विभज्य तन्वन्तङ्गं बलभद्रकं भवत्कमपि त्वद्बलभीतं दैत्यं त्वद्बलगतमन्यथा भगवन् कल्पितविजेतृवहने समरे परयूतगं स्वधयिततरं श्रीदामानमदत्ताः पराजितो भक्तदासतां प्रथयन् एवं बहुषु विभूमन् बालेषु वहस्सु वाह्यमानेषु रामविजितप्रलम्बो जहारतं दूरतो भवद्भीत्यां त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनिविहितगरिमभरे दैत्यस्वरूपमागाद्य द्रूपात् सहि बलोऽपि चिकितोऽभूत् उच्चतया दैत्यतनोस्वन्मुखमालोक्य दूरतो रामः विगतभयो दृढमोष्ट्या वृषदुष्टं सपदि पिष्टवानेनम् हत्वा दानववीरं प्राप्तं बलमालिलिङ्गितप्रेम्णा तावन्मिलतो युवयो शिरसि कृत पुष्पवृष्टिरमरगणैः शिरसि कृत पुष्पवृष्टिरमरगणैः आलम्भो भुवनानां प्रालम्भं निधनमेव मारचयन् कालं विहाय सद्यो लोलम्बरुचे हरे हरे क्लेशा रामसखः क्वापि दिने